अकल्पयन् वेदाहमेतं पुरुषं महान्तं आदित्यवर्णं तमसत्पारे सर्वाणि रूपाणि वेष्टधीरः नामानि कृत्वा ध्रुवदण्डरात्रे भाता पुरस्ताद्यमुदा गहार चक्रप्रविद्वान् प्रतिशतदुष्टः त्वमेवं विद्वान् अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनाकं महिमानसुजन्ते यत्र पूर्वे साध्या सन्ति देवाः ॐ अभ्यस्तम्भूतपृथिवी रसाश्च विश्वकर्मणः समभरतदाभि तस्य त्वस्ताभिदध्रूपमेति तत्पुरुषस्य विश्वमाजानमग्निता विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरीचीनां परमुच्यन्ते वेदसः यो देवेभ्यः आतपते यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्म्यं जनयन्तः देवा अग्रे तथा ब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असनवसे श्रेश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनव्यार्थं शिष्टं मनुष्यान तमुं मनुष्यान सर्वं मनुष्यान ॐ शान्ते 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 शान्तिः हरिः ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्वजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीर्मणपगामिनी यस्यां हिरण्यं विन्देयं गावस्वं पुरुषानहम् अश्वपूर्वां व्रतमध्यां हस्तिनादप्रबोधिनी विषयं दिशतीमुपक्वये स्फीर्मो देवीर्जुषतां सांसो अश्वतां तर्पयन्ते पद्मे स्थितां पद्मवर्णान् त्वामिहोपक्वये श्रियं मनसा मम कोटं वाच सत्यमशीमहि पशूनागुं रूपमन्नते श्रीहिंसय भूतामयि सम्भवकर्तमा विषयं भाषय मे कुले मन्दरं पद्ममालिनीं आपष्टधन्दुसिद्धानि चिक्लेतवसन्तगृहे निजदेवीं मातरं श्रियं भासय मे कुले आर्द्रां यत्करिणीं यस्तिं पिङ्गळां पद्ममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां पुष्टिं पिङ्गळां पद्ममालिनीं तां हिरण्यं प्रभूतं तावोदाश्वान् विन्देयं पुरुषानहं महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ शान्ति शान्ति शान्तिः हरिः ॐ भूमिर्भुवनाध्यार्वर्णान्तरिक्षं वहित्वा उपस्य देव्यर्देहे मन्नादामन्नाया ध्यायाददेशस्य वहद्युभिः अस्य प्राणाधपानहस्यं तस्य गतिरोचनाध्यक्षन् महिषस्वः यत्वा कृष्णपरो भवमन्यरा यदवत्याः सुकल्पमध्येतस्य वपनस्यद्वीपयामति यस्य मन्यपरो प्रश्नपृथिवी मनसद्वसे आदित्याभिषेकध्येव नतवत्करमाभरन् मेदिनी देवी वसुन्धरा शाग्ने सात्यायने सीधा समुद्रवते साभित्रे हनो देवी मत्यकीं महोधरणे महाव्यतिष्ठात् शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणे इन्द्रिणे व्यापिने सरसरिदिह वायुमते चन्द्रपरिमेदिने संघाय विष्णुपत्नीं महीं देवीं माधवीं माधवप्रियां लक्ष्मीं वेदकीं देवीं नमामि वल्लभां धनुर्धरायै सर्वदि
धीमहि तन्नो प्रचोदयात्। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ प्रभूतं पार्थिवानि बिम्हमेर्धागन्धुः अर्थभाय विष्णोः द्रुमति वै सोमसि विष्णवे त्वा तथश्च प्रियमभिपादोष्याम् नरो यत्र हे भयभो वदन्ति गुरुक्रमश्च स हि बन्धुरिष्टाः विष्णोदेव त्वं परमश्च विद्ये। ॐ शान्तिः शान्तिः।